चतुरः काकः एकः काकः अस्ति तदा ग्रीष्मकालः काकस्य पिपासा जलम् आवश्यकम् अत्र पश्यति जलम् नास्ति तत्र पश्यति जलम् नास्ति कुत्रापि जलम् नास्ति काकः कष्टेन बहुदूरं गच्छति तत्र सः एकं घटं पश्यति काकस्य अतीव संतोषः भवति किन्तु घटे स्वल्पं एव जलम् अस्ति काकः किं करोति जलं कथं पिबामि इति काकः चिन्तयति काकः चतुरः सः एकं उपायं करोति शिलाखण्डं आनयति घटे स्थापयति पुनः गच्छति शिलाखण्डं आनयति घटे स्थापयति पुनः गच्छति पुनः शिलाखण्डं आनयति पुनः घटे स्थापयति जलम् उपरि उपरि आगच्छति काकः संतोषेण जलं पिबति अन्यत्र गच्छति काकः चतुरः किल Thousands of free Sanskritam stories in Sarala Sanskritam as picture videos, comic books, audio books and story books. Visit gurukula.com.